नमः शिवाय संवत्सरा शिवाय भद्रेश्वराय प्रतिष्ठानं समर्पयामि। वधु ओम दिव्य स्वस्व समभूत सर्वगुण समन्विता स्नानार्थं प्रतिगृह्यता। नमः शिवाय भद्रेश्वराय वधु स्नानं समर्पयामि। ततः शर्करा एकोरस समर्भूता शर्करा पुष्टिकारिका बलपाहरिका दिव्या स्नानार्थं प्रतिगृह्यता। नमः शिवाय संवत्सरा शिवाय भद्रेश्वराय शर्करा स्नानं समर्पयामि। पंचामृत समायुक्त स्नानार्थं प्रतिगृह्यता। हर हर महादेव शंभो। समर्पयामि। तत्पुरुषाय त्वयि महादेवाय धीमहि हरि नमः शिवाय भवभद्रेश्वराय। हर हर महादेव जलन्तलिङ्गमजटमुद्यतकारिणः अमृतेन दुष्टरमादे।